सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स पूरिन्ता पारमी सब्बे सब्बे पच्चेकनायका शिवली गुणतेजेन परित्तं तं बनामहेन जालीति जालितां आयि स्वाहा बुद्धसामि बुद्ध सत्यं वदमुत्तरो नाम जिनो सब्बधम्मेषु चक्षुमायितो शतसहस्रं कप्पे उपज्जिनायको शिवली च महातेरो सौरवोपच्चयादिनं पियो देवमनुस्सानं पियो ब्राह्मणमुत्तमो पियो नागसुपन्नानं निरीन्द्रियं नमामहं नासं सीमोचमेसि संनानजालीति सञ्जलिं सदेव मनुस्सपूजितं सब्बलाभा उपेन्तु मे सत्ताहं द्वारमूलोऽहं महादुःखसमर्पितो माता मे चन्ददानेन एव मासि सुदुःखिता केशेषु दिग्धमादेषु अरहद्दमपापुनि देवमनुत्सा च पच्चयानुपनिष्टिमङ्गदमुत्तरनामं च विपस्सिं च विनायकं सम्पूजयिं पमुदितो पच्चयेहि विशेषतो ततो ते संविशेषेण कम्मानमिपुरुत्तमं लाभं लभामि तद्वत् वनिगामि जले तले तदा देवोपनीते ममत्ताय मामति पच्चये महावीरो ससङ्गो लोकनायको उपट्ठितो मया बुद्धो गन्त्वा रेवतमद्धस ततो जेतवनं गन्त्वा एतदग्गेटपेसिमं रेवतं दशनत्थाय यदा याति विनायको तिस्सभिक्खुसासेहि सः लोकज्ञनायको लाभीनं शिवलीयज्ञो मम शिष्येषु भिक्खवो सब्बलोकहितो सत्ताहितयि परिशासु मं किलेशा जापिता मह्यं भवा सभ्येदमूहता नागो च बन्धनं चित्वा विहरामि अनासवो स्वागतं वत मे याति बुद्धसिद्धस्स सन्धिकेरिसो विद्या अनुपत्तो कथं बुद्धस्स शासनं पठि संविदातस्सो च विमुखाभि च अट्टमो छलविन्यासज्जिकता कथं बुद्धस्स शासनं बुद्धपुत्रो महातेरो शिवलीजिन सावको उग्रतेजो महावीरो तेजसा जिन शासनं रक्षन्तो शीलतेजेन धनवन्तो यशस्विनो एवं तेजानुभावेन सदा रक्षन्तु शिवलीकपट्टायेति बुद्धस्स बोधिमूले निषीदयि मारसेन प्रमद्दन्तो सदा रक्षन्तु शिवली दशपारमितं पत्तो तो तब जीजिन सासने गोतमं सक्य बुद्धो तेरे नमम शिवली महासावका असीतिं सुपुन्नते यशस्विनो भवभोगे अग्लाभिषु उत्तमो तेन शिवली एवं अचिन्त्या बुद्धा बुद्धधम्मा अचिन्त्या अचिन्त्येषु प्रसन्नानां विपाको होति अचिन्त्यो ते संवद्येन शीलेन कान्ति मित्रबलेन च तेऽपि त्वं अनुरक्खन्तु सर्वदुःखविनाशनं ते संसज्जेन शीलेन कान्ति मित्रबलेन च तेऽपि त्वं अनुरक्खन्तु सर्वभयविनाशनं ते संसज्जेन शीलेन कान्ति मित्रबलेन च तेऽपि त्वं अनुरक्खन्तु सर्वरोगविनाशनं। भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। पूरेन्ता पारमीदब्बे सब्बे पच्चेकनायका शिवली गुणतेजेन परितं तं वनामयेन जालीति जालितां आयुयामि स्वाहा। बुद्धसामि बुद्धसत्यं वधुमुत्तरो नाम जिनो सब्बधम्मेषु चक्षुमायितो सतसहस्रं मे कप्पे उपज्जिनायको शिवली च महातेरो सौरवोपच्चयादिनं पियो देवमनुष्यानं पियो ब्राह्मणमुत्तमो यो नागसुपन्नानं निरीन्द्रियं नमामहं नासं सीमोचमेसि संनानजालीति सञ्जलिं सदेव मनुष्यपूजितं सब्बलाभा उपेन्तु मे सत्ताहं द्वारमूलोऽहं महादुःखसमर्पितो माता मे चन्ददानेन एव मासि सुदुःखिता केशेषु दिग्धमालेषु अरहद्दमपापुनि देवमनुत्सा च पच्चयानुपनिष्ठिमा मधुमुत्तरनामं च विपस्सिं च विनायकं सम्पूजयिं प्रमुदितो पच्चयेहि विशेषतो ततो ते संविशेषेण कम्मानमिपुरुत्तमं लाभं लभामि तद्वत् वनेगामि जले तले तदा देवोपनीते ममत्ताय मामति पच्चये महावीरो ससंगो लोकनायको उपट्ठितो मया बुद्धो गन्त्वा रेवतमद्धस ततो जेतवनं गन्त्वा एतदग्गेटपेशिमं रेवतं दशनत्थाय यदा याति विनायको भिक्कुशासेहि सः लोकज्ञनायको लाभीनं शिवलीयज्ञो मम शिष्येषु भिक्खवो सर्वलोकहितो सत्तागित्तयि परिशासु मं किलेशा जापिता मह्यं भवा सभ्येदमूहता नागो च बन्धनं चित्वा विहरामि अनासवो स्वागतं वत मे आदि बुद्धसिद्धस्स सन्धिकेतिसो विद्या अनुपत्तो कथं बुद्धस्स शासन विमुखोचलविन्यासज्जिकता कथं बुद्धस्य शासनं बुद्धपुत्रो महातेरो सीवलीजिन सावको उग्रतेजो महावीरो तेजसा जिन शासनं रक्षन्तो शीलतेजेन धनवन्तो यशस्विनो एवं तेजानुभावेन सदा रक्षन्तु सीवलीकपट्टायिति बुद्धस्य बोधिमूले निषीदयिमारसेन प्रमद्दन्तो सदा रक्षन्तु सीवली दशपारमिता पत्तो तब्बजीजिन शासने गोतमं शक्यपुत्रो धीरेण मम सीवली महासावका अशीतिं सुपुन्नते यशस्विनो भवभोगे अग्रलाभिषु उत्तमो तेन सीवली एवं अचिन्त्या बुद्धा बुद्धधम्मा अचिन्त्या अचिन्त्येषु प्रसन्नानां विपाको होति अचिन्त्यो ते संवद्येन शीलेन कान्तिमित्रबलेन च तेऽपि त्वं अनुरक्षन्तु सर्वदुःखविनाशनं ते संसज्जेन शीलेन कान्तिमित्रबलेन च तेऽपि त्वं अनुरक्षन्तु सर्वभयविनाशनं ते संसज्जेन शीलेन कान्तिमित्रबलेन च तेऽपि त्वं अनुरक्षन्तु सर्वरोगविनाशनं भगवतो अरहतो सम्मा सम्बुद्धस्य नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य पूरयन्ता पारमीदब्बे सब्बे पच्चेकनायका सीवली गुणदे तेजेन परितं तं वनामयेन जालीति जालितां आयुयानि स्वाहा बुद्धसामि बुद्धसत्यं वधुमुत्तरो नाम जिनो शब्दं नेतु जग्गुमायितो सतसहस्रं निकप्पे उपज्जिनायको सीवली महातेरो सौरवो पच्चयादिनं पियो देवमनुस्सानं पियो ब्राह्मणमुत्तमो पियो नागसुपन्नानं निरीन्द्रियं नमामहं नासं सीमोचमेसि संनानाजालीति सञ्जलिं सदेवमनुस्सपूजितं सब्बलाभ उपेन्तु मे सत्ताहं द्वारमूलोऽहं महादुःखसमर्पितो माता मे चन्ददानेन एव मासि सुदुःखिता केशेषु दिग्धमालेषु अरहद्दमपापुनि देवमनुत्सा च पच्चयानुपनिष्ठिमं नामं च विपस्सिं च विनायकं सम्पूजयिं प्रमुदितो पच्चयेहि विशेषतो ततो ते संविशेषेण कम्मानमिपुरुत्तमं लाभं लभामि तद्वत् वनेगामि जले तले तदा देवोपनीतेहि ममत्ताय महामति पच्चयेहि महावीरो ससङ्गो लोकनायको उपट्ठितो मया बुद्धो गन्त्वा रेवतमद्दस ततो जेतवनं गन्त्वा एतदग्गेटपेसिमं रेवतं दशनाथाय यदा याति विनायको तिस्बिकुसासेहि सालोकज्ञनायको लाभीनं जीवलीयज्ञो मम शिष्येषु भिक्खवो सर्वलोकहितो सत्ताहितै परिशासु मां किलेशा जापिता मह्यं भवा सभ्ये समूहता नागोच बन्धनं चित्वा विहरामि अनासवो स्वागतं वत मे याति बुद्धसिद्धस्य सन्धिकेतिसो विद्या अनुपत्तो कथं बुद्धस्य शासनं पठि संविदातसो च विमुखाभि च अट्टमोचल विन्यासज्जिकता कथं बुद्धस्य शासनं बुद्धपुत्रो महातेरो सीवलीजिन सावको उग्रतेजो महावीरो तेजसा जिन शासनं रक्षन्तो शीलतेजेन धनवन्तो यशस्विनो एवं तेजानुभावेन सदा रक्षन्तु सीवलीकपट्ट इति बुद्धस्य बोधिमूले निषीदयि मारसेन प्रमदन्तो सदा रक्षन्तु शिवली दशपारमितपत्तो तब्बजीजिन शासने गोतमं शक्यपुत्रो धीरेण मम शिवली महासावका असीतिं सुपुन्नत्यो भवभोगे अग्लाभिषु उत्तमो तेन जीवली एवं अचिन्त्या बुद्धा बुद्धधम्मा अचिन्त्या अचिन्त्येषु प्रसन्नानां विपाको होति अचिन्त्यो ते संवद्येन शीलेन कान्तिमित्रबलेन च तेऽपि त्वम् अनुरक्खन्तु दुःख विनाशनं ते संसज्जेन शीलेन कान्तिमित्रबलेन च तेऽपि त्वम् अनुरक्खन्तु सर्वभय विनाशनं ते संसज्जेन शीलेन कान्तिमित्रबलेन च तेऽपि त्वम् अनुरक्खन्तु सर्वरोग विनाशनं।